श्रीलक्ष्मीनारायण कवच। श्रीभैरव उवाच अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मा लोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमार्तार्केश्वरः वायुश्च बलवान् लोके वरुणो यादसाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादीश्च किं वक्ष्येऽहमतः परं कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्रीलक्ष्मीनारायणकवचस्य शिवः ऋषिः त्रिष्टुप्छन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। पूर्णेन्दुवदनं पीता वसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवो अवतु मे मस्तकं शशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः हसः नेत्रोऽवताल्लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीमुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः अं आं इं इं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हसः लक्ष्मी नृसिंहकः ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः गं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः टं टं डं ढं कटिं पातु नारायणाय नायकः तं थं दं धं पातु चोरु नमो लक्ष्मी जगतपतिः पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातु जङ्घे हसः लक्ष्मी गदाधरः शं सं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत् लंक्ष्यः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् नं नं यं नं मं मे पातु लक्ष्मीशः सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु यमो मां दक्षिणे पातु नैऋत्यां नैऋतिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मावरुत् उत्तरे धनदः पाया देशान्यामीश्वरोऽवतु वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीषाः परमार्थदाः अनन्तः पात्वधो नित्य मूर्ध्वे ब्रह्मावताच्च मां दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः
दामोदरोऽवतात् सायं निषादौ नरसिंहकः सङ्कर्षणोऽर्धरात्रेव्यात् प्रभातेव्यात् त्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः रणे राजकुले द्युते विवादे शत्रुसङ्कटे ॐ ह्रीं हसः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः ह्रीं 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 हः हा हसौ हः हसौ वह्निर्वतान्माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतेदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवोकसां दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्ये लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठे नित्यं कवचं मनमुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेद् मोक्षं स साधकः गन्धाष्टकेन विलिखेद्रौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेद् गुटिकामूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः गुरुपदे शतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्ष्य पुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वात्तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचेलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् श्रीविष्णुस्तोत्रम् नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारण नमस्ते बहुरूपाय रूपाय महात्मने सर्वैकरूपरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परमज्ञानरूपिणे सद्भक्तजनवात्सल्य शालिने मङ्गलात्मने यस्यावताररूपाणि यर्चयन्ते मुनीश्वराः तमादिपुरुषं देवं नमामि ह्यर्थसिद्धये श्रुतयोऽयं न जानन्ति न जानन्ति च शूरयः तं नमामि जगद्धेतुं समायं चाप्यमायिनं यस्यावलोकनं चित्रं मायोपद्रवकारणं जगद्रूपं जगद्धेतुं तं वन्दे सर्ववन्दितं यत्पादाम्बुजकिञ्चिल्क सेवारक्षितमस्तकाः अवापुः परमां सिद्धिं तं वन्दे कमलाधवं यस्य ब्रह्मादयो देवा महिमानं न वै विदुः अत्यासन्नं च भक्तानां तं वन्दे भक्तसङ्गिनं यो देवस्त्यक्तसङ्गानां शान्तानं करुणार्णवं करोति आत्मनः सङ्गः तं देवं सङ्गवर्जितं यज्ञेश्वरं यज्ञकर्म सुनिष्ठितं
नमामि यज्ञफलदं यज्ञकर्मप्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणम् हरिरूपी महादेवः शिवरूपी जनार्दनः इति लोकस्य नेता यस्तं नमामि जगद्गुरुं ब्रह्माद्या अपि देवेशा यन्मायापाशयन्त्रिताः न जानन्ति परं भावं तं वन्दे सर्वनायकं यत पदमस्थोऽपि योग्यानां दूरस्थ इव भासते प्रमाणातीत सद्भावस्तं वन्दे ज्ञानसाक्षिणं यन्मुखाद् ब्राह्मणो जातो बाहुभ्यां क्षत्रियो जनी ऊर्वोर्वैश्यः समुत्पन्नः पदभ्यां शूद्रोऽभ्यजायत मनसश्चन्द्रमा जातो जातः सूर्यश्च चक्षुषः मुखादग्निस्तथेन्द्रश्च प्राणाद्वायुर्यजायत ऋग्यजुःसामरूपाय सत्यस्वरगतात्मने षडङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मा लोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमार्तार्केश्वरः वायुश्च बलवान् लोके वरुणो यादसाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादीश्च किम वक्ष्येऽहमतः परं कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुपछन्दो देवता च लक्ष्मीनारायणो मतः रमाबीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्रीलक्ष्मीनारायणकवचस्य शिवहर्षिः त्रिष्टुपछन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः पूर्णेन्दुवदनं पीता वसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवो अवतु मे मस्तकं शशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः हसः नेत्रोऽवताल्लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीमुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः अं आं इं इं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हसः लक्ष्मी नृसिंहकः ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः गं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः टं टं डं ढं कटिं पातु नारायणाय नायकः तं थं दं धं पातु चोरु नमो लक्ष्मी जगतपतिः पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः
यं रंग लंग वंग पातु जंघे हसः लक्ष्मी गदाधरः शं सं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथांगभृत लंक्ष्यः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् ङं णं यं नं मं मे पातु लक्ष्मीशः सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु यमो मां दक्षिणे पातु नैऋत्यां नैऋतिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मावरुत उत्तरे धनदः पाया देशान्यामीश्वरोऽवतु वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीषाः परमार्थदाः अनन्तः पात्वधो नित्य मूर्ध्वे ब्रह्मावताच्च मां दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरो वतात्सायं निषादौ नरसिंहकः संकर्षणोर्धरात्रेव्यात् प्रभातेव्यात्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः रणे राजकुले द्युते विवादे शत्रुसङ्कटे ॐ ह्रीं हसः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः ह्रीं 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 हः हा हसौ हः हसौ वह्निर्वतान्माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतेदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्ये लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठे नित्यं कवचं मनमुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेद्मोक्षं स साधकः गन्धाष्टकेन विलिखेद्रौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेद् गुटिकामूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः गुरुपदे शतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्ष्यपुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वात्तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचेलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् श्रीविष्णुस्तोत्रम् नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारण नमस्ते बहुरूपाय रूपाय महात्मने सर्वैकरूपरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय
परमज्ञानरूपिणे सद्भक्तजनवात्सल्य शालिने मङ्गलात्मने यस्यावताररूपाणि यर्चयन्ते मुनीश्वराः तमादिपुरुषं देवं नमामि ह्यर्थसिद्धये श्रुतयोऽयं न जानन्ति च शूरयः तं नमामि जगद्धेतुं समायं चाप्यमायिनं यस्यावलोकनं चित्रं मायोपद्रवकारणं जगद्रूपं जगद्धेतुं तं वन्दे सर्ववन्दितं यत्पादाम्बुजकिञ्चिल्क सेवारक्षितमस्तकाः अवापुः परमां सिद्धिं तं वन्दे कमलाधवं यस्य ब्रह्मादयो देवा महिमानं न वै विदुः अत्यासन्नं च भक्तानां तं वन्दे भक्तसङ्गिनं यो देवस्त्यक्तसङ्गानां शान्तानं करुणार्णवं करोति आत्मनः सङ्गः तं देवं सङ्गवर्जितं यज्ञेश्वरं यज्ञकर्मसुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्मप्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणं हरिरूपी महादेवः शिवरूपी जनार्दनः इति लोकस्य नेता यस्तं नमामि जगद्गुरुं ब्रह्माद्या अपि देवेशा यन्मायापाशयन्त्रिताः न जानन्ति परं भावं तं वन्दे सर्वनायकं यत पदमस्थोऽपि योग्यानां दूरस्थ इव भासते प्रमाणातीत सद्भावस्तं वन्दे ज्ञानसाक्षिणं यन्मुखाद् ब्राह्मणो जातो बाहुभ्यां क्षत्रियो जनी ऊर्वोर्वैश्यः समुत्पन्नः पदभ्यां शूद्रोऽभ्यजायत मनसश्चन्द्रमा जातः सूर्यश्च चक्षुषः मुखादग्निस्तथेन्द्रश्च प्राणाद्वायुर्यजायत ऋग्यजुः-सामरूपाय सत्यस्वरगतात्मने षडङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। अधुना देवि वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मा लोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमार्तार्केश्वरः वायुश्च बलवान् लोके वरुणो यादसाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादीश्च किम वक्ष्येऽहमतः परं कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुपछन्दो देवता च लक्ष्मीनारायणो मतः रमाबीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्रीलक्ष्मीनारायणकवचस्य शिवहर्षिः त्रिष्टुपछन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः पूर्णेन्दुवदनं पीता वसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवो अवतु मे मस्तकं शशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः हसः नेत्रोऽवताल्लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु
लक्ष्मी दामोदरः प्रभुः श्रीमुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः अं आं इं इं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हसः लक्ष्मी नृसिंहकः ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः गं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः चं छं जं झं पातु शिस्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः टं टं डं ढं कटिं पातु नारायणाय नायकः तं थं दं धं पातु चोरु नमो लक्ष्मी जगतपतिः पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातु जङ्घे हसः लक्ष्मी गदाधरः शं सं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत् लंक्ष्यः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् ङं णं यं नं मं मे पातु लक्ष्मीशः सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु यमो मां दक्षिणे पातु नैऋत्यां नैऋतिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मावरुत् उत्तरे धनदः पाया देशान्यामीश्वरोऽवतु वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीषाः परमार्थदाः अनन्तः पात्वधो नित्य मूर्ध्वे ब्रह्मावताच्च मां दशदिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरो वतात्सायं निषादौ नरसिंहकः सङ्कर्षणोर्धरात्रेव्यात् प्रभातेव्यात् त्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः रणे राजकुले द्युते विवादे शत्रुसङ्कटे ॐ ह्रीं हसः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः ह्रीं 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 हः हा हसौ हः हसौ वह्निर्वतान्माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतेदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवोकसां दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्ये लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठे नित्यं कवचं मनमुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेद्मोक्षं स साधकः गन्धाष्टकेन विलिखेद्रौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेद् गुटिकामूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः गुरुपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्ष्य पुरश्चर्या फलमाप्नोति साधकः
बहुनोक्तेन किम देवी कवचस्यास्य पार्वती विनानेन न सिद्धिशान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात् परम् अभक्ताय न दातव्यं कुचेलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायण प्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। श्रीविष्णुस्तोत्रम्। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारण नमस्ते बहुरूपाय रूपाय महात्मने सर्वैकरूपरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परमज्ञानरूपिणे सद्भक्तजनवात्सल्य शालिने मङ्गलात्मने यस्यावताररूपाणि यर्चयन्ते मुनीश्वराः तमादिपुरुषं देवं नमामि ह्यर्थसिद्धये श्रुतयोऽयं न जानन्ति च शूरयः तं नमामि जगद्धेतुं समायं चाप्यमायिनं यस्यावलोकनं चित्रं मायोपद्रवकारणं जगद्रूपं जगद्धेतुं तं वन्दे सर्ववन्दितं यत्पादाम्बुजकिञ्चिल्क सेवारक्षितमस्तकाः अवापुः परमां सिद्धिं तं वन्दे कमलाधवं यस्य ब्रह्मादयो देवा महिमानं न वै विदुः अत्यासन्नं च भक्तानां तं वन्दे भक्तसङ्गिनं यो देवस्त्यक्तसङ्गानां शान्तानं करुणार्णवं करोति आत्मनः सङ्गः तं देवं सङ्गवर्जितं यज्ञेश्वरं यज्ञकर्म सुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्मप्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणं हरिरूपी महादेवः शिवरूपी जनार्दनः इति लोकस्य नेता यस्तं नमामि जगद्गुरुं ब्रह्माद्या अपि देवेशा यन्मायापाशयन्त्रिताः न जानन्ति परं भावं तं वन्दे सर्वनायकं यत पदमस्थोऽपि योग्यानां दूरस्थ इव भासते प्रमाणातीत सद्भावस्तं वन्दे ज्ञानसाक्षिणं यन्मुखाद् ब्राह्मणो जातो बाहुभ्यां क्षत्रियो जनी ऊर्वोर्वैश्यः समुत्पन्नः पदभ्यां शूद्रोऽभ्यजायत मनसश्चन्द्रमा जातः सूर्यश्च चक्षुषः मुखादग्निस्तथेन्द्रश्च प्राणाद्वायुर्यजायत ऋग्यजुः-सामरूपाय सत्यस्वरगतात्मने षडङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। अधुना देवि वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मा लोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमार्तार्केश्वरः वायुश्च बलवान् लोके वरुणो यादसाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादीश्च किम वक्ष्येऽहमतः परं कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः
त्रिष्टुपछन्दो देवता च लक्ष्मीनारायणो मतः रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्रीलक्ष्मीनारायणकवचस्य शिवहर्षिः त्रिष्टुपछन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। पूर्णेन्दुवदनं पीता वसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवो अवतु मे मस्तकं शशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। हसः नेत्रोऽवताल्लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीमुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः। अं आं इं इं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हसः लक्ष्मी नृसिंहकः। ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। गं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं टं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरु नमो लक्ष्मी जगतपतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे हसः लक्ष्मी गदाधरः। शं सं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लंक्ष्यः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। ङं णं यं नं मं मे पातु लक्ष्मीशः सकलं वपुः। इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु। यमो मां दक्षिणे पातु नैऋत्यां नैऋतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मावरुत्। उत्तरे धनदः पाया देशान्यामीश्वरोऽवतु। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीषाः परमार्थदाः। अनन्तः पात्वधो नित्य मूर्ध्वे ब्रह्मावताच्च मां। दशदिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरोऽवतात् सायं निषादौ नरसिंहकः। सङ्कर्षणोर्धरात्रेव्यात् प्रभातेव्यात् त्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्युते विवादे शत्रुसङ्कटे। ॐ ह्रीं हसः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः। ह्रीं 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 हः हा हसौ हः हसौ वह्निर्वतान्माधवः। ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः। श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतेदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवोकसां
दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्ये लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठे नित्यं कवचं मनमुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेद् मोक्षं स साधकः गन्धाष्टकेन विलिखेद्रौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेद् गुटिकामूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः गुरुपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्ष्यपुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वात्तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचेलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् श्रीविष्णुस्तोत्रम् नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारण नमस्ते बहुरूपाय रूपाय महात्मने सर्वैकरूपरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परमज्ञानरूपिणे सद्भक्तजनवात्सल्य शालिने मङ्गलात्मने यस्यावताररूपाणि यर्चयन्ते मुनीश्वराः तमादिपुरुषं देवं नमामि ह्यर्थसिद्धये श्रुतयोऽयं न जानन्ति च शूरयः तं नमामि जगद्धेतुं समायं चाप्यमायिनं यस्यावलोकनं चित्रं मायोपद्रवकारणं जगद्रूपं जगद्धेतुं तं वन्दे सर्ववन्दितं यत्पादाम्बुजकिञ्चिल्क सेवारक्षितमस्तकाः अवापुः परमां सिद्धिं तं वन्दे कमलाधवं यस्य ब्रह्मादयो देवा महिमानं न वै विदुः अत्यासन्नं च भक्तानां तं वन्दे भक्तसङ्गिनं यो देवस्त्यक्तसङ्गानां शान्तानं करुणार्णवं करोति आत्मनः सङ्गः तं देवं सङ्गवर्जितं यज्ञेश्वरं यज्ञकर्म सुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्मप्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणं हरिरूपी महादेवः शिवरूपी जनार्दनः इति लोकस्य नेता यस्तं नमामि जगद्गुरुं ब्रह्माद्या अपि देवेशा यन्मायापाशयन्त्रिताः न जानन्ति परं भावं तं वन्दे सर्वनायकं यत पदमस्थोऽपि योग्यानां दूरस्थ इव भासते प्रमाणातीत सद्भावस्तं वन्दे ज्ञानसाक्षिणं यन्मुखाद् ब्राह्मणो जातो बाहुभ्यां क्षत्रियो जनी ऊर्वोर्वैश्यः समुत्पन्नः पदभ्यां शूद्रोऽभ्यजायत मनसश्चन्द्रमा जातः सूर्यश्च चक्षुषः मुखादग्निस्तथेन्द्रश्च प्राणाद्वायुर्यजायत ऋग्यजुः सामरूपाय सत्यस्वरगतात्मने
षडङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। अधुना देवि वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः। यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मा लोकपितामहः। ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमार्तार्केश्वरः। वायुश्च बलवान् लोके वरुणो यादसाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः। यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादीश्च किम वक्ष्येऽहमतः परम्। कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुपछन्दो देवता च लक्ष्मीनारायणो मतः। रमाबीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्रीलक्ष्मीनारायणकवचस्य शिवः ऋषिः त्रिष्टुपछन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। पूर्णेन्दुवदनं पीता वसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवो अवतु मे मस्तकं शशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। हसः नेत्रोऽवताल्लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीमुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः। अं आं इं इं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हसः लक्ष्मी नृसिंहकः। ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। गं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं टं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरु नमो लक्ष्मी जगतपतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे हसः लक्ष्मी गदाधरः। शं सं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लंक्ष्यः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। ङं णं यं नं मं मे पातु लक्ष्मीशः सकलं वपुः। इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु। यमो मां दक्षिणे पातु नैऋत्यां नैऋतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मावरुत्। उत्तरे धनदः पाया देशान्यामीश्वरोऽवतु। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीषाः परमार्थदाः। अनन्तः पात्वधो नित्य मूर्ध्वे ब्रह्मावताच्च मां। दशदिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरोऽवतात् सायं
निषादौ नरसिंहकः संकर्षणोर्धरात्रेव्यात् प्रभातेव्यात् त्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः रणे राजकुले द्युते विवादे शत्रुसङ्कटे ॐ ह्रीं हसः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः ह्रीं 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 हः हा हसौ हः हसौ वह्निर्वतान् माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतेदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवोकसां दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्ये लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठे नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेद्मोक्षं स साधकः गन्धाष्टकेन विलिखेद्रौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेद् गुटिकामूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः गुरुपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्ष्यपुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिशान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वात्तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचेलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् श्रीविष्णुस्तोत्रम् नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारण नमस्ते बहुरूपाय रूपाय महात्मने सर्वैकरूपरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परमज्ञानरूपिणे सद्भक्तजनवात्सल्य शालिने मङ्गलात्मने यस्यावताररूपाणि यर्चयन्ते मुनीश्वराः तमादिपुरुषं देवं नमामि ह्यर्थसिद्धये श्रुतयोऽयं न जानन्ति च शूरयः तं नमामि जगद्धेतुं समायं चाप्यमायिनं यस्यावलोकनं चित्रं मायोपद्रवकारणं जगद्रूपं जगद्धेतुं तं वन्दे सर्ववन्दितं यत्पादाम्बुजकिञ्चिल्क सेवारक्षितमस्तकाः अवापुः परमां सिद्धिं तं वन्दे कमलाधवं यस्य ब्रह्मादयो देवा महिमानं न वै विदुः अत्यासन्नं च भक्तानां तं वन्दे भक्तसङ्गिनं यो देवस्त्यक्तसङ्गानां शान्तानं करुणार्णवं करोति आत्मनः सङ्गः तं देवं सङ्गवर्जितं
यज्ञेश्वरं यज्ञकर्म यज्ञकर्मसु निष्ठितं नमामि यज्ञफलदं यज्ञकर्मप्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणं हरिरूपी महादेवः शिवरूपी जनार्दनः इति लोकस्य नेता यस्तं नमामि जगद्गुरुं ब्रह्माद्या अपि देवेशा यन्मायापाशयन्त्रिताः न जानन्ति परं भावं तं वन्दे सर्वनायकं यत पदमस्थोऽपि योग्यानां दूरस्थ इव भासते प्रमाणातीत सद्भावस्तं वन्दे ज्ञानसाक्षिणं यन्मुखाद् ब्राह्मणो जातो बाहुभ्यां क्षत्रियो जनी ऊर्वोर्वैश्यः समुत्पन्नः पदभ्यां शूद्रोऽभ्यजायत मनसश्चन्द्रमा जातो जातः सूर्यश्च चक्षुषः मुखादग्निस्तथेन्द्रश्च प्राणाद्वायुर्यजायत ऋग्यजुःसामरूपाय सत्यस्वरगतात्मने षडङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः।